वेलकम टू EPG पाठशाला। स्वागतं भवद्भ्यः। त्रयोदशः पाठः प्रचलति। अस्मिन् पाठे मुख्याः अंशाः भवन्ति दूराद्धूते च, हैः प्रयोगे हैहयोः, गुरोरनृतोऽनन्त्यस्यापि एकैकस्य प्राचाम्, अप्लुतवदुपस्थिते इत्यादीनि सूत्राणि विचार्यन्ते। तत्र प्रथमं दूराद्धूते च इति सूत्रम्। दूरात् हूते च इति पदच्छेदः वाक्यस्य टेः प्लुतः उदात्तः इत्यधिकारे इदं सूत्रं। तत्र हूतम् इत्यस्य आह्वानम् इत्यर्थः। एवञ्च दूरात् आह्वाने यद्वाक्यं तस्य टेः प्लुतः स्यात् इति सूत्रार्थः। उदाहरणं सक्तून् पिब पिब देवदत्ता इति। अस्मिन् वाक्ये देवदत्ता इत्यत्र अन्ते तकारोत्तरवर्तीयः अकारः सः टिः भवति, तस्य प्लुतः। एतत् सूत्रम् अधिकृत्य शेखरे केचन विचाराः प्रवृत्ताः, तान् पश्यामः। सूत्रे दूरपदेन किं विवक्षितम् इति विचारः। तत्र शेखरे वाक्यं दृश्यते। यावति देशे प्राकृतप्रयत्नोच्चारितं सम्बोध्यमानः न शृणोति किन्तु अधिकं प्रयत्नम् अपेक्षते तावत् दूरम् इति। इत्युक्ते ह्वानक्रियापेक्षं दूरत्वम् आश्रीयते, न तु श्रोतृपुरुषापेक्षं। तथा हि यदा श्रोता स्वाभाविकप्रयत्नेन उच्चारितं न शृणोति दूरे विद्यमानत्वात्, तदा अधिकप्रयत्नम् आदाय आह्वानं क्रियते, तदा तु स शृणोति तदा स दूरे विद्यते इत्युच्यते। तादृशमेव दूरत्वं सूत्रस्थदूरपदेन विवक्षितम् इति। इदानीं दूरादाह्वानम् इत्यनेन किं विवक्षितम्? अत्र शेखरे विद्यते दूरादाह्वानं च दूरात् बोधनस्य उपलक्षणं, न तु सम्बोधनविभक्तिनियामकस्य अभिमुखीकृत्य बोधनरूपस्य सम्बोधनस्य उपलक्षणम्। आगच्छतु भवान् देवदत्तः इत्येवम् आह्वानस्यापि सम्भवात् इति। तदाशयः दूरादाह्वानम् इति सम्बोधनमात्रोपलक्षणम् इति तत्त्वबोधिनीकारादयः आहुः। तन्न समीचीनं। तथा सति आगच्छतु भवान् देवदत्तः इत्यादि स्थले प्लुतो न सिद्ध्येत्। तथा हि सम्बोधनं नाम अभिमुखीकृत्य बोधनम्। अभिमुखीकरणं च सम्बोधनप्रथमान्तपदेन भवति खलु। तथा च यत्र सम्बोधनप्रथमान्तप्रयोगपूर्वकं दूरादाह्वानं तत्रैव सूत्रमिदं प्रवर्तेत। आगच्छतु भवान् देवदत्तः इत्यादि स्थले सम्बोधनप्रथमान्तपदप्रयोग अभावात् प्लुतः न सिद्ध्येत् इति। तथा सति दोषः। तस्मात् दूरादाह्वानम् इत्यनेन दूरात् बोधनम् इत्येतावानेव अर्थः ग्राह्यः। अत्र भाष्यमपि प्रमाणं। तथा हि आकडारादेकासंज्ञा इति सूत्रे नदीगुरुसंज्ञयोः समावेशे किं फलम् इति विचारावसरे गुरोरनृतोऽनन्त्यस्यापि एकैकस्य प्राचाम् इत्यनेन विहितप्लुतः वात्सीबन्धुः इत्यादि स्थलेपि सिद्ध्यति इति इत्युक्तं भाष्ये। वात्सीबन्धुः इत्यत्र सम्बोधनप्रथमान्तत्व अभावात् कथं तदुदाहरणत्वं स्यात्? तस्मात् दूरात् ज्ञापनमात्रं दूरादाह्वानम् इति स्वीकरणीयम् इति नागेशस्य अभिप्रायः। शेखरे अनन्तरं विद्यते उपलक्षणत्वात् असत्यपि आह्वाने भवति तदाह सक्तून् इत्यादि इति। दूरादाह्वानम् इत्यत्र यदि यथाश्रुतार्थः स्वीक्रियेत तर्हि आगच्छ देवदत्त इत्येवं
യത്ര ആഹ്വാനമസ്തി തത്രൈവ പ്ലുതഃ സ്യാത്. ആഗച്ഛ ഇത്യേവം ആഹ്വാനം യത്ര അസ്തി തത്രൈവ പ്ലുതഃ സ്യാത്. തസ്മാത് ദൂരാദാഹ്വാനം ഇതി ദൂരാത് ബോധനസ്യ ഉപലക്ഷണം ഇതി സ്വീകൃതം. തഥാ ച ആഹ്വാന അഭാവേപി പ്ലുതഃ സിദ്ധ്യതി. യഥാ സക്തൂൻ പിബ ദേവദത്ത ഇത്യുദാഹരണേ ആഹ്വാനം നാസ്തി, തഥാപി പ്ലുതലാഭഃ. അനന്തരം ശേഖരേ വിദ്യത്തെ അത്രാപി ദൂരാദ്ഭൂതേ ഇത്യേതത് അനുവൃത്തസ്യ പദസ്യേത്യസ്യ വിശേഷണം തേന ഹൂയമാനാർത്ഥവാചിനഃ പദസ്യൈവ തേഹ പ്ലുതഃ തച്ച രൂഢം യൗകികം വാ ഇത്യന്യദേതത് ഇതി. തദ് വിവരണം പ്രത്യഭിവാദേ അശൂദ്രേ ഇത്യത്ര അധികൃതേ പദസ്യ ഇത്യത്ര പ്രത്യഭിവാദേ ഇത്യസ്യ വിശേഷണതയാ അന്വയ സ്വീകാരാത് യഥാ പ്രത്യഭ്യുദ്യമാനാർത്ഥവാചിനഃ പദസ്യൈവ തേന സൂത്രേണ പ്ലുതഃ തഥാ അത്രാപി ദൂരാദ്ഭൂതേ ഇത്യേതത് അധികൃതേ പദസ്യേത്യത്ര വിശേഷണം ഇതി സ്വീക്രിയത്തെ. തഥാ ച ദൂരാദ്ഭൂതേ യത് പദം തദന്തസ്യ വാക്യസ്യ ടേഃ പ്ലുതഃ ഇതി നിഷ്കൃഷ്ടഃ സൂത്രാർത്ഥഃ. എവഞ്ച ഹൂയമാനാർത്ഥവാചിനഃ പദസ്യൈവ പ്ലുതഃ അനേന വിധീയത്തെ. സക്തൂൻ പിബ ദേവദത്ത ഇത്യത്ര ഹൂയമാനഃ അർത്ഥഃ ദേവദത്തഃ തദ്വാചി ദേവദത്ത ശബ്ദഃ തദന്തം വാക്യം സക്തൂൻ ഇത്യാദി. ഹൂയമാനാർത്ഥവാചി ച പദം രൂഢം യൗകികം വാ ഭവിതുമർഹതി. യഥാ സക്തൂൻ പിബ ഗോപാല ഇത്യാദി സ്ഥലെ ഗോപാല ഇത്യേതത് യൗകികം ഭവതി. ഏതാവാൻ ശേഖരേ വിചാരः പ്രസ്തുതः. അനന്തരം ഹൈഹേ പ്രയോഗേ ഹൈഹയോः ഇതി സൂത്രം. അത്ര സൂത്രേ ദൂരാദ്ഭൂതേ വാക്യസ്യ പ്ലുതഃ ഇതി പദാന്യനുവർത്തന്തെ. നിയമാർത്ഥത്വം അംഗീകൃത്യ വൃത്തികാരാദിരീത്യ ഇദം സൂത്രം കൗമുദ്യാം വ്യാഖ്യാതം. തഥാ ഹി ഏതയോः പ്രയോഗേ ദൂരാദ്ഭൂതേ യദ്വാക്യം തത്ര ഹൈഹയോരേവ പ്ലുതഃ സ്യാത്. ഹേ രാമ രാമ ഹൈ ഇതി. ഹൈ ഹേ ഇതി സംബോധനദ്യോതകൗ ശബ്ദൗ. ലോകേ കേവലാഭ്യാമപി ഹൈ ഹേ ശബ്ദാഭ്യാം സംബോധനം ദൃശ്യത്തെ. തസ്മാത് ഹൂയമാനാർത്ഥവാചകത്വം ഹൂയമാനാർത്ഥദ്യോതകത്വം വാ തയോരസ്തി. തഥാ ച ആഗച്ഛ ദേവദത്ത ഹേ ഇത്യേവം വാക്യാന്തെ പ്രയുജ്യമാനയോः തയോः ദൂരാദ്ഭൂതേ ച ഇത്യനേന പ്ലുതഃ സിദ്ധ്യത്യേവ. അനന്ത്യയോരപി ഗുരോരനൃതോ അനന്ത്യസ്യാപി ഏകൈകസ്യ പ്രാചാം ഇതി സൂത്രേണ സിദ്ധ്യതി പ്ലുതഃ. തതശ്ച പ്ലുതവിദ്യാർത്ഥമിദം ന ആവശ്യകം കിന്തു നിയമാർത്ഥമിദം. തഥാ ഹി ഹൈ ഹേ പദവതി വാക്യേ യസ്മിൻ വാക്യേ ഹൈ ശബ്ദോ വാ ഹേ ശബ്ദോ വാ വർത്തത്തെ താദൃശേ വാക്യേ ഹൈഹയോരേവ പ്ലുതഃ ഇതി. പ്രയോഗഗ്രഹണ അഭാവേ വാക്യാന്ത ഹൈഹേ പ്ലുതഃ ഏവ തദ്വാക്യ പ്രാപ്ത പ്ലുതാന്തരം നിവർത്തയേത്. പ്രയോഗഗ്രഹണേ തു അന്ത്യോ വാ അനന്ത്യോ വാ യസ്മിൻ വാക്യേ ഹൈ ശബ്ദഃ ഹേ ശബ്ദോ വാ അസ്തി തത്ര തയോരേവ പ്ലുതഃ നാന്യസ്യ ഇതി നിയമഃ സിദ്ധ്യതി. ശേഖരേ തത്ര വിധിസൂത്രത്വം അസ്യ പ്രതിപാദിതം. കേചിത്തു ഇത്യാഹുഃ ഇത്യന്തേന വാക്യസമുദായേന. തഥാ ഹി ഹൈ ഹേ ഇത്യനയോः ഹൂയമാനാർത്ഥവൃത്തിത്വം നാസ്തി. തഥാ ച ദൂരാദ്ഭൂതേ ച ഇത്യനേന വാ ഗുരോരനൃതോനന്ത്യസ്യാപി ഏകൈകസ്യ പ്രാചാം ഇത്യനേന വാ തയോः പ്ലുതഃ ന സിദ്ധ്യതി ഇതി കൃത്വാ വിദ്യർത്ഥമേവ ഇദം വചനം. തത്ര ഹൈഹയോः ഇത്യംശേന ലഭ്യഃ പ്ലുതഃ വാക്യാന്ത്യത്വേ സത്യേവ ഭവതി. വാക്യസ്യ ടേ പ്ലുതഃ ഇത്യധികാരാത്. ആഗച്ഛ ഹേ ഇത്യുദാഹരണം. ദ്വിതീയേന ഹൈഹേ ഇത്യംശേന അനന്ത്യയോः പ്ലുതഃ ലഭ്യത്തെ. ഹേ രാമ ഇത്യുദാഹരണം. പ്രയോഗഗ്രഹണേന യത്ര സംബോധനപ്രഥമാന്തപ്രയോഗ അനന്തരം തയോः പ്രയോഗः
यथा राम हे इत्येवं तत्र सम्बोधनान्तप्रयोगेणैव आभिमुख्यस्य द्योतितत्वात् द्योत्याभावात् अनर्थकयोः तयोः प्लुतसिद्ध्यर्थम् एवञ्च हैहयोरेवेति नियमाभावात् हैहे प्रयोगवति वाक्ये तयोरपि भवति अन्यस्यापि यथायोगं प्लुतः भवेदेव इति नागेशस्य सिद्धान्तः। अनन्तरं शेखरे विद्यते यत्तु अयं हूयमानार्थपदस्य टेः प्लुतस्य बाधकः तक्रकौण्डिन्यन्यायात् इति तन्न शिव हे इत्यादौ तस्य अप्राप्तेः तन्यायविषयाभावात् इति कश्चन पूर्वपक्षः निरस्तः। तथा हि तद्विवरणं भवति। दूराद्धूते च इत्यनेन वाक्यान्तस्य हूयमानार्थपदस्य टेः प्लुतः उच्यते। अनेन तु तस्यैव वाक्यस्य हैहे शब्दवत्वे सति विधीयमानप्लुतः तं प्लुतं बाधते। यथा ब्राह्मणेभ्यो दधि दीयतां तक्रं कौण्डिन्याय इत्युक्ते कौण्डिन्याय दधिदानस्य संभवेपि दधि न दीयते किन्तु तक्रमेव दीयते। एवं दूराद्धूतवाक्यानां टिः प्लवतां हैहे प्रयोगवतः वाक्यस्य हैहे शब्दः प्लवताम् इत्युक्ते हैहे प्रयोगवति वाक्ये टेः प्लवनस्य संभवेपि न प्लवते किन्तु हैहे शब्दः एव प्लवते इति हरदत्तस्य आशयः। तदयुक्तमिति इदानीं नागेशः प्रतिपादयति। तथा हि तक्रदानस्य दधिदानबाधकत्वं प्रति तदप्राप्तियोग्ये अचारितार्थ्यं बीजम्। प्रकृते दूराद्धूते च इति सूत्रस्य अप्रवृत्तिस्थले यदि हैहे सूत्रस्यापि अप्रवृत्तिः स्यात् तर्हि हैहे सूत्रस्य दूराद्धूतसूत्रबाधकत्वं वक्तुं शक्यते। परन्तु राम हे इत्यादौ सम्बोधनप्रथमान्तपद अनन्तरप्रयुक्तयोः हैहयोः हूयमानार्थवृत्तित्व अभावात् तादृशस्थले दूराद्धूते चेति सूत्रस्य अप्रवृत्तिः तत्र हैहे सूत्रस्य चारितार्थ्यसम्भवात् तदप्राप्तियोग्ये अचारितार्थ्यं बीजम् अत्र वक्तुं न शक्यते इति कृत्वा हरदत्तोक्तं बाधकत्वं न युज्यते इति नागेशस्य अभिप्रायः। अनन्तरं गुरोरनृतोऽनन्त्यस्याप्येकैकस्य प्राचाम् इति सूत्रस्य व्याख्यानम्। अत्र शेखरे दूरत्वञ्चात्र अविवक्षितं तेन प्रत्यभिवादे भोराजन्य इत्यस्य विषयेपि अस्य प्रवृत्तिः तद्विषयेपि उपलक्ष्य बोधनसम्भवात् सर्वप्लुतप्रकरणस्य तु न शेषः इति वाक्यं वर्तते। तद्विवरणं दूराद्धूते च इति सूत्रात् दूराद्धूतपदमनुवर्त्य दूराद्धूते यद्वाक्यं तस्य ऋद्भिन्नस्य अनन्त्यस्यापि गुरोः वा प्लुतः स्यात् इति सूत्रार्थः उच्यते। हूतशब्दस्य आह्वानम् इत्यर्थः। तच्च साक्षाद्बोधनस्य उपलक्षणम्। दूरादित्यस्य अनुवृत्तिः वस्तुतः नास्ति, अनुवर्तनेपि तदर्थविवक्षा नास्ति। तथा हि प्रत्यभिवादे अशूद्रे भोराजन्यविषां वेति वाच्यं दूराद्धूते च इति त्रिभिः वचनैः वाक्यस्य टेः प्लुतो विहितः स एव अनन्त्यस्यापि अनेन सूत्रेण विधीयते। यदि दूरादित्यस्य विवक्षा स्वीक्रियेत तर्हि प्रत्यभिवादे अशूद्रे भोराजन्यविषां वेति वाच्यम् इति सूत्रद्वयविषये दूरादाह्वान अभावात् तद्विषये इदं सूत्रं न प्रवर्तयत। तत्र शेखरे वाक्यम् उक्तं सर्वप्लुतप्रकरणस्य तु न शेषः इति। तस्य कोऽर्थः यदि प्लुतप्रकरणे पठितानां सर्वेषामपि प्लुतविधायकसूत्राणां विषये सूत्रस्य अस्य प्रवृत्तिरिष्टा तर्हि वाक्यस्य टेः प्लुतः उदात्तः इत्यनेन सहैव अधिकारसूत्रतया इदं सूत्रं पठितम् अभविष्यत्। तथा तु पाणिनिना न कृतम् इत्यतः प्रत्यभिवादे शूद्रे भोराजन्यविषां वेति वाच्यं दूराद्धूते च इति वचनत्रयस्यैव इदं सूत्रं शेषभूतं न तु अन्येषाम् इति स्वीकर्तव्यम्।
अनन्तरं शेखरे वाक्यमस्ति अपिशब्दः यथा प्राप्त टिसमुच्चयार्थः यदि तु गुरोः सन्निधानात् अन्त्यो गुरुरेव समुच्चीयेत तदा अन्त्यलघुमति अनन्त्यगुरौ एतस्य अन्त्यलघु दूराद्धूते च इत्यादीनां दुर्वारत्वेन प्लुतसमावेशापत्तिः एकैकग्रहणं तु एतद्विहितानामेव पर्यायार्थं स्यात् तेन यत्र अन्त्योऽपि गुरुः अनन्त्यगुरुद्वयं वा तत्रैव पर्यायः स्यात् इति तस्य विवरणं सूत्रस्थेन अपिशब्देन किं समुच्चीयते इति विचारः अपिशब्देन यथा प्राप्त टिरेव समुच्चीयते इति स्वीकर्तव्यम् अनन्त्यस्य अन्त्यस्यापि ऋकारभिन्नस्य एकैकस्य गुरोः प्लुतः इति नार्थः किन्तु अनन्त्यस्य ऋकारभिन्नस्य एकैकस्य गुरोः प्लुतः वाक्यस्य टेरपि प्लुतः इत्येवं वाक्यस्य टेः इत्येतदेव प्लुत एव समुच्चीयते अन्यथा यस्मिन् वाक्ये अन्त्यो वर्णः लघुरस्ति अनन्त्याश्च सन्ति गुरवः तस्मिन् वाक्ये अन्त्यलघुवर्णे दूराद्धूते च इति सूत्रविहितप्लुतः प्राप्नोति तत्समकालमेव अनन्त्यगुरुषु गुरोरनृत इति सूत्रविहितः प्लुतः इति एकस्मिन्नेव वाक्ये प्लुतद्वयप्रसङ्गः एकस्यैव तु प्लुतः इष्यते ननु एकैकग्रहणेन प्लुतद्वयप्राप्तिः वारयितुं शक्यते खलु एकैकस्य इत्युक्तत्वात् कथं द्वयोः प्लुतः भवति इति चेत् तथा न शक्यते वक्तुं यस्मिन् वाक्ये अनन्त्यश्च अन्त्यश्च गुरुरस्ति अथवा यस्मिन् वाक्ये अनन्त्याः बहवः गुरवः स्युः तादृशस्थले एकैकस्यैव गुरोः प्लुतः इति कथनेन अनेकस्य गुरोः युगपत्प्लुतप्राप्तिः वारयितुं शक्यते एवञ्च तादृशस्थले चरितार्थम् एकैकग्रहणं वाक्यान्त्यलघौ दूराद्धूते च इत्येतत् सूत्रविहितप्लुतस्य पर्यायार्थं न उपयुज्यते इति अनन्तरं शेखरे विद्यते अनुदात्तं पदमेकवर्ज्यमिति तु त्रिपाद्यान्न प्रवर्तते इति तदाशयः वाक्यस्य टेः प्लुत उदात्तः इत्यधिकृत्य प्लुतो विधीयते यस्मिन् वाक्ये यस्य वर्णस्य स्थाने प्लुतः उदात्तो विधीयते तस्मिन् अन्येषां सर्वेषां वर्णानाम् अनुदात्तं पदमेकवर्ज्यमिति परिभाषया अनुदात्तस्वरो भविष्यति प्लुतोदात्तयोः सन्नियोगशिष्टत्वाच्च उदात्तविरहेण प्लुतो न भविष्यति तथा च तया परिभाषयैव प्रकृते अनेकप्लुतवारणं सम्भवतीति एकैकग्रहणं व्यर्थं खलु इति पूर्वपक्षः स्वरितत्वप्रतिज्ञानात् तस्याः परिभाषायाः त्रिपाद्याम् अप्रवृत्तिः इति स्वरितो वानुदात्ते पदादौ इति सूत्रे भाष्ये सिद्धान्तितत्वात् प्रकृतसूत्रे एकैकग्रहण अभावे अनेकप्लुतप्रसङ्गः स्यादेव तस्मात् तद्दोषपरिहाराय एकैकग्रहणम् आवश्यकम् इति सिद्धान्तः अनन्तरं शेखरे विद्यते प्राचामिति तु पक्षे सर्वेषां प्लुताभावार्थम् इति इत्युक्ते सूत्रे प्राचामिति पदं विद्यते तेनैव अनेकप्लुतवारणं सम्भवति तथा च एकैकग्रहणं पुनः व्यर्थम् इत्याक्षेपः प्राचामिति ग्रहणस्य विकल्पः फलम् यदि एकैकग्रहणम् अकृत्वा अनन्त्यस्य गुरोः प्लुतः प्राचाम् इत्येव उच्येत तदा तदभावे वाक्यस्य टेः प्लुतः इति वचनेन विहितः प्लुतः स्यात् तथा च वाक्यस्य टेः प्लुतः अनन्त्यस्य गुरोः प्लुतः इति वचनयोरेव पर्यायेण प्रवृत्तिः स्यात् अनन्त्यस्य गुरोः प्लुतः इत्यनेन उच्यमानः प्लुतः युगपत् अनन्त्येषु बहुषु प्राप्नुयात् एकैकग्रहणे कृते तु तेनैव विकल्पे सिद्धे अनेकप्लुतवारणे च सिद्धे प्राचाङ्ग्रहणस्य प्रयोजनान्तरं व्याख्यायते तथा हि प्राचामिति पृथक् सूत्रं गुरोरनृतो अनन्त्यस्याप्येकैकस्य इत्यत्र योगः विभज्यते
प्राजाम् इत्यत्र अयमर्थः। ततश्च सर्वप्लुतः विकल्पेन भवति इत्यर्थः तेन फलति। प्राजां मतेन सर्वप्लुतः भवति, सर्वः अपि प्लुतः प्राजां मतेन भवति इत्येव। सा च व्यवस्थितविभाषा। तथा हि अग्नीत्प्रेषणे परस्य च इत्यनेन विहितप्लुतः ओश्रावय आश्रावय इति शब्दद्वयं यज्ञकर्मणि प्लुतविशिष्टमेव उच्चारणीयम् इति तेन विधीयते। उद्धर आहर इत्यादौ उद्धरा उद्धर आहरा आहर इति विकल्पेन प्लावयितुं शक्यते। अग्नीदग्नीन् विहर इत्यत्र तु प्लुतो न कर्तव्य एव। एवञ्च अग्नीत्प्रेषणविषये यदिदं वैविध्यं तत् व्यवस्थितविभाषा आश्रयणेन भाष्ये समर्थितम्। तदर्थं प्राचाम् इति उपयुज्यते। अनन्तरम् अप्लुतवदुपस्थिते इति सूत्रं व्याख्यातम्। वेदस्य पदपाठे प्रक्षिप्यमाणः इति शब्दः उपस्थितः इत्युच्यते। उपस्थिते परे प्लुतः अप्लुतवद् भवति इति सूत्रार्थः। प्लुते अप्लुतसादृश्यम् अधिदिश्यते। अप्लुतस्य दीर्घस्य यथा प्रकृतिभावो नास्ति तथा अस्य प्लुतस्यापि प्रकृतिभावो नास्ति इति यावत्। यथा सुश्लोका इति वेदस्थं प्लुतविशिष्टं पदं पदपाठे उपस्थितपरगत्वे सुश्लोका इति इत्यत्र सन्धिं कृत्वा सुश्लोकेति इति प्रकृतिभाव अभावे एकादेशः क्रियते। सूत्रे अप्लुतवत् इति वत्कर्णस्य किं प्रयोजनम् इति इदानीं विचार्यते। अप्लुत उपस्थिते इत्येव सूत्रमस्तु, अप्लुतवत् इति मास्तु, तदा को दोषः इति चेत् पर्युदासमाश्रित्य अप्लुतः इत्यत्र पर्युदासमाश्रित्य उपस्थिते परे प्लुतस्य स्थाने प्लुतभिन्नः प्लुतसदृशः स्यात् इति सूत्रार्थः। प्लुतभिन्नः प्लुतसदृशः दीर्घ एव। अप्लुते विधीयमाने कारणस्य प्लुतस्य निवृत्तिः। कारणनिवृत्तौ प्रकृतिभावरूपं कार्यमपि न भविष्यति। अप्लुतवद्भावे विधीयमाने तु कार्यमेव निवर्तते, कारणं तिष्ठति। यद्यपि सुश्लोका इति सुश्लोकेति इत्यादौ प्लुतकार्यस्य प्रकृतिभावस्य निषेधे वा कारणस्य प्लुतस्यैव निषेधे वा नास्ति फलेभेदः कोऽपि, तथापि प्रगृह्यस्थले फलभेदः अस्त्येव। तथा हि प्रगृह्यसंज्ञकानाम् अग्नि गुरु इत्यादीनां प्लुते कृते ततः उपस्थिते च परे हे अग्नि इति हे गुरु इति इत्येवं स्थिते प्लुतस्य कारणस्य निषेधे कृते प्लुत तत्कार्ययोरभावेपि प्रगृह्यत्व तत्कार्ये भवतः। ततश्च अग्नि इति गुरु इति इत्येवं रूपापत्तिः। अप्लुतवद्भावे तु प्लुतोऽपि सिद्ध्यति, प्रगृह्याश्रयः प्रकृतिभावोऽपि सिद्ध्यति। अग्नि इति गुरु इति इत्येव इष्टं रूपं लभ्यते। अत्र अग्नि इति दीर्घस्य स्थाने अग्नि इत्येवं प्लुते कृतेपि तस्य असिद्धत्वात् दीर्घस्यैव प्रगृह्यसंज्ञा। तदनुकरणभूते अग्नि इत्यत्रापि प्रकृतिवदनुकरणम् इति न्यायेन प्रगृह्यसंज्ञा। अनन्तरं शेखरे वाक्यमस्ति प्रसज्यप्रतिषेधेन व्याख्यानं तु न युक्तम् इत्यादि। अर्थात् अप्लुतवदुपस्थिते इत्यत्र यदि पर्युदासः सूत्रकृत अभिमतः तर्हि लाघवात् अप्लुत उपस्थिते इति वा दीर्घ उपस्थिते इत्येव वा सूत्रतं स्यात्। तस्मात् अप्लुतवत् इति शब्दे प्रसज्यप्रतिषेधेन उपस्थिते परे प्लुतः प्लुतवत् न स्यात् इति व्याख्यानम् उचितम् इति कश्चन आक्षेपः। सः खण्ड्यते नागेशेन। तथा हि यदि प्रसज्यप्रतिषेधः आश्रीयेत
ततोपि लाघवानुरोधेन अष्टमाध्याये प्लुतप्रकरणे एव उपस्थिते न इति सूत्रितं स्यात्। तस्मात् षष्ठाध्याये कृतस्य सूत्रस्य पर्युदासेन व्याख्यानमेव लाघवात् युक्तम्। तत्र कश्चित् आक्षेपः, यदि पर्युदासः तर्हि अग्नी इति स्थिते अप्लुतवद्भाव प्रगृह्याश्रय प्रकृतिभावयोः युगवत् प्राप्तौ परत्वात् प्रकृतिभावं बाधित्वा अप्लुतवद्भावे अग्नी इति जाते प्रगृह्याश्रयस्य प्रकृतिभावस्य बाधितत्वात् अभावात् सवर्णदीर्घः प्राप्नोति। तस्मात् पर्युदासेऽपि दोष एव इत्याक्षेपः। तत्र समाधानम्, अग्नी इति प्लुतविशिष्टे स्थिते इति शब्दसमभिव्याहार अपेक्षत्वात् बहिरङ्गम् अप्लुतवद्भावं बाधित्वा वर्णमात्रापेक्षत्वेन अन्तरङ्गः प्रकृतिभावः एव प्रथमं प्रवर्तते। तथा च सदोषः पर्युदासे नास्ति। अनन्तरं शेखरे वाक्यं विद्यते, प्लुते कृतेऽपि तस्य असिद्धत्वात् दीर्घत्वबुद्धिवत् तद्गतं प्रगृह्यत्वम् अनुकार्ये सुलभम्। अनुकरणे तु प्रकृतिवदनुकरणम् इत्यतिदेशात् तत्त्वम् इति। अर्थात् वेदस्थः यः इति शब्दः तद्भिन्नः इति शब्दः उपस्थितः इत्युच्यते। अग्निशब्दस्य सम्बोधनप्रथमाद्विवचनान्तम् अग्नीपदम्। तत्र प्लुते कृते अग्नी इति। ततः इति शब्दे परे अप्लुतवद्भावेन प्लुताश्रयप्रकृतिभावनिवृत्तावपि प्रगृह्याश्रयप्रकृतिभावः भवत्येव। अस्मिन् उदाहरणे इति शब्दः अग्नीपदस्य अनुकरणत्वद्योतनार्थो वा भवितुमर्हति, पाठार्थो वा भवितुमर्हति। यदि पदपाठार्थः तर्हि अग्नी इत्यस्य अनुकरणत्वं नास्ति। अनुकरणत्वे तदभावे वा त्रिमात्रिकस्य कथं प्रगृह्यत्वम् इति प्रश्नः। अप्लुतवद्भावेन प्लुतकार्यमेव निवर्तते, न प्लुतस्य निवृत्तिः। तथा च ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रेण दीर्घस्य विहिता प्रगृह्यसंज्ञा कथमत्र भवेत्? अत्र समाधानं, प्लुतविधायकशास्त्राणि त्रिपादीस्थत्वात् प्रगृह्यसंज्ञाशास्त्रं प्रति असिद्धानि। ततश्च त्रिमात्रत्वे सत्यपि प्रगृह्यसंज्ञां प्रति दीर्घत्वात् प्रगृह्यसंज्ञा सिद्ध्यत्येव। तस्यां सत्यां तन्निबन्धनः प्रकृतिभावश्च सिद्ध्यति। अग्नीपदस्य अनुकरणत्वे तु द्विवचनान्तत्वाभावात् कथं प्रगृह्यसंज्ञा इति अन्यः प्रश्नः। तत्र समाधानं, प्रकृतिवदनुकरणमिति न्यायेन अनुकरणे प्रकृतिवद्भावः अतिदिश्यते। तथा च अनुकार्यस्य या प्रगृह्यसंज्ञा सा अनुकरणस्यापि सिद्ध्यति इति।